नमस्कार। जैसा कि हम जानते हैं, हमारे विश्व में अनेक भाषाएं बोली जाती हैं और हर एक भाषाओं की उत्पत्ति संस्कृत भाषा से हुई है। इसीलिए संस्कृत भाषा को भाषाओं की जननी मानते हैं। तो ये कार्यक्रम भाषवती प्रथम भाग एकादश वर्गाय संस्कृत से पाठ्य पुस्तकम के अष्टम पाठ संगीतानुरागी सुवर्ण से ली गई है। आज हम देखते हैं इसी कार्यक्रम का दूसरा भाग। जनहा उपविष्टा सन्ति, श्रद्धया शुण्वन्ति, भक्तिया शुण्वन्ति। आ पुराण शास्त्र में समीपे एक बालः उपविष्टः, उपविष्ट उपविष्टः इति आसीन इत्यर्थः। तत्र उपविष्टः आसीत् एकः बालः। राजा बालकं पश्यति, बालकोपि महाराजस्य मुखं पश्यति। महाराजस्य मुखे किम् अस्ति? महाराजस्य मुखे स्मश्रुणि सन्ति, कुर्चम् अस्ति, कुर्चमिति बिरकेशः अस्ति। ललाटे किम् अस्ति? न ललाटे तिलकम् अस्ति। अप्रसन्न वदन, महाराजस्य वदनम् अति सुन्दरम् अस्ति। सिंहासने उपविष्टः अस्ति स बालकः। महाराजस्य मुखं पश्यति, महाराज बालकस्य मुखं पश्यति, बालकः महाराजस्य मुखं पश्यति। महाराज मध्ये कथयति, भो पुराणशास्त्रीन्, एषः यः बालकः तत्र उपविष्टः स कः? पुराणशास्त्री वदति, एषः मम पुत्रकः। न स किं भवान् यथा पुराणपाठं करोति, पुराणं वाचयति, पुराणं श्रावयति, जनः पुराणं शृण्वन्ति, स तथा करिष्यति? स बालक सविनयं वदति, महाराज संगीते मम अनुराग अस्ति, मम रुचि अस्ति। पुनः राजा वदति, भो बाल वत्स, संगीते अनुराग अस्ति, तर्हि एकं संगीतं गायतु। स बालकः ततः परं पुनः सम्यक् उपविशति, एकं सुन्दरं श्लोकं गायति। किं गायति? कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभं नास्तानासाग्रे मणिमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपाल चूड़ामणि। एवं प्रकारेण सम्यक्तया तत्र एकं श्लोकं गायति सुवर्णः। राजा प्रसन्न भवति, महाराज करतालिकां करोति, तथा परं स एकं उपढौकनम् अंगवस्त्रं प्रददाति, एकं ताम्बूलमपि प्रददाति। प्राचीनकाले एषा परम्परा, यदि कश्चित् आनन्दितः भवति, मुग्धः भवति महाराज, स अन्यस्य कृते एकं ताम्बूलं ददाति, च ताम्बूलम् एकं ददाति, पुनः एकम् अङ्गवस्त्रं ददाति। अङ्गवस्त्रं स्वीकरोति, ताम्बूलं स्वीकरोति, एषः सुवर्णः प्रसन्नः भवति। ततः परं महाराज कथयति, भो पुराणशास्त्रीन्, बालकः समीचीनः अस्ति, उत्तमः अस्ति, सङ्गीते अनुराग अस्ति, अभ्यासं कारयतु। यदि सम्यक् अभ्यासं करोति तर्हि स सिद्धिं प्राप्स्यति, स दक्ष सङ्गीतज्ञरूपेण परिचितो भविष्यति, ख्यातो भविष्यति। विना अभ्यासं विषं विद्या, अभ्यास यदि नास्ति विद्यापि विषतुल्यं भवति। अतः संगीतम् एका विद्या भवति, अतः सम्यक् अभ्यासं करयतु। महाराजस्य वचनं श्रुत्वा पुनः पुराणशास्त्री यदा गृहं गच्छति, बालकस्य सुवर्णस्य संगीताभ्यासं सम्यक् रूपेण कारयति, नित्यम् अभ्यासं करोति, प्रतिदिनम् अभ्यासं करोति। अभ्यासं कृत्वा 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 एतादृश सङ्गीतनिपुणः स भवति, कालान्तरे स उत्तमसङ्गीतज्ञः इति परिचयं प्राप्नोति। सर्वे सुवर्णं जानन्ति,
संगीतानुरागी सुवर्णः इदानीं संगीत विशारद सुवर्ण रूपेण परिचितः सर्वत्र अत्र तत्र सर्वत्र तत्र एवं प्रकारेण अभ्यासं कृत्वा शास्त्री पुनश्च स्वगृहाय प्रतिगच्छति पुत्रमपि नयति एवं प्रकारेण विषयस्य समाप्तिः भवति तर्हि इदानीं केचन प्रश्नाः सन्ति अहं पृच्छामि भवन्तः ये जानन्ति ते हस्तान् उपरि कुर्वन्तु उत्तरमपि प्रयच्छन्तु इदानीम् अहं पृच्छामि कः मास्ति वेङ्कटेशः मास्ति वेङ्कटेशः कः मास्ति वेङ्कटेशः कन्नडभाषायाः कश्चित् साहित्यिकः कन्नडभाषया साहित्यं सः लिखितवान् एकम् उपन्यासमपि लिखितवान् यस्य नाम भवति सुवर्णः तर्हि सुवर्णः कस्य पुत्रः सुवर्णः कस्यचित् पुराणशास्त्रिणः पुत्रः पुराणशास्त्री इति अस्य अर्थः भवति पुराणं ये पठन्ति पुनः जनान् श्रावयन्ति ते पुराणशास्त्रिणः इति वयं जानीमः कुत्रचित् पुराणपण्डा इति कथयन् मन्दिरेषु ते उपविश्य पुराणपाठं कुर्वन्ति सामान्याः जनाः भक्त्याः पुराणं शृण्वन्ति भक्त्या तर्हि पुराणशास्त्रिणः पुत्रः भवति सुवर्णः सुवर्णस्य रुचिः कुत्र आसीत् सुवर्णस्य रुचिः सङ्गीते आसीत् अतः कथ्यते सङ्गीतानुरागी सुवर्णः तत्र केचन क्लिष्टाः शब्दाः सन्ति सङ्गत्या अत्र सम् उपसर्ग गम् धातु तीन प्रत्यय सङ्गत्या इत्यस्य अर्थः भवति सङ्गतिद्वारा यथा सुवर्ण सङ्गीतस्य सङ्गतिद्वारा सर्वत्र परिचयं प्राप्नोति पूर्वमहम् उक्तवान् शोभावहम् इति अस्य अर्थः भवति शोभाम् आवहति इति शोभावहम् अपरम् एकं पदं वदामि गण्डस्थले गण्डस्थलम् इत्यस्य कः अर्थः कपोले एतद् भवति गण्डस्थलम् एतद् भवति गण्डस्थलं यत्र श्मश्रूणि तिष्ठन्ति गण्डस्थले एवं प्रकारेण विषयस्य समाप्तिः भवति सम्यक् अभ्यासं भवन्तः कुर्वन्ति चेत् भवन्तः अपि संस्कृते तत्र संस्कृतविदाः भविष्यन्ति संस्कृतेन वक्तुं पारयिष्यन्ति लिखितुं पारयिष्यन्ति पठितुं पारयिष्यन्ति विषयमाध्यमेन भाषामाध्यमेन यदा संस्कृतं वयं पठामः संस्कृते ज्ञानं भवति अन्यथा संस्कृतविषये पठित्वा अन्यभाषया लिखित्वा संस्कृतविषयज्ञानं भवति संस्कृतज्ञानं न भवति स्मरन्ति किल अहं यद्यद् उक्तवान् सम्यक् अभ्यासं कुर्वन्तु यथा सुवर्ण अभ्यासं कृतवान् तथा निपुणः सञ्जातः सङ्गीते तत् भवन्तः अपि सुनिपुणाः भवन्तु इति मम इच्छा ईश्वरस्य अपि इच्छा नमो नमः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखहाग् भवेत् ओम शांति शांति शांति। तो आज हमने देखा संगीतानुरागी सुवर्ण का दूसरा भाग। ठीक ऐसे ही कुछ कार्यक्रम लेके हम उपस्थित होते हैं अगले अध्याय में। तब तक के लिए आज्ञा लेते हैं। नमस्कार।